मुकाश्रिपोनश्रिमनाभवा विद्यं दनस्तवर्जिनो विशल्योपानवाकुम्भुता अनीशन्नश्वेशवः पुरश्च निशङ्कते याते हेतर्मेणुष्टम हस्ते बभूव चेतनः या उमान् विश्वलक्ष्मयक्ष्मया परिपूजा नमस्ते अस्वायुधाजानादताय लक्ष्मेः बाभ्यां सुदे नमः बाहुभ्यां तव तन्मने हरिते तन्मनो हेतिरक्ष्मान् प्रणक्तभिस्वतः अतोजे सुदेस्तवारे अस्मन्निते हितं नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय कालाग्निकालाय रुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। नमो हिरण्यवाहवे नाम्ये निशां तपतये नमो नमः। वृक्षेभ्यो हरिकेशेभ्यो पशूनां पतये नमो नमः। सस्मिञ्चराय ऋषिमते पतीनां पतये नमो नमः। प्रत्युजाय निव्याजिनेन्नानां पतये नमो नमः। हरिकेशाय पवीतिने पुष्णानां पतये नमो नमः। पवनसिरे जगतां पतये नमो नमः। मंत्रिणे वाणिजाय कक्षानां पतये नमो नमः। स्तोताय हन्त्याय वनानां पतये नमो नमः। रोहिताय स्तपतये वृक्षाणां पतये नमो नमः। मंत्रिणे वाणिजाय कक्षानां पतये नमो नमः। भुवन्तहे वारिवस्त्रतां यौषधीनां पतये नमो नमः। कृष्णवेताय तावते सत्त्वनां पतये नमः। नमः सहमानाय दिव्यादिनः यातिनीनां पतये नमो नमः। खगपाय निषङ्गिने सेनानां पतये नमो नमः। निषङ्गणयतिमते तत्कलानां पतये नमो नमो। वञ्चते हरिवञ्चते स्तायूनां पतये नमो नमो। निचेरवे परिचरायारण्यानां पतये नमो नमः। श्रीकादिभ्यों विजाकुम्भ्यों उष्णतां पतये नमो नमः। नभ्यो नन्दरस्य हास्यनां पतये नमो नमः। नभ्यो तन्वाभ्यश्चवो नमो नमः। आतन्वानेभ्यः सानेभ्यश्चवो नमो नमः। आगच्छभ्यो विष्णुभ्यश्चवो नमो नमः। सद्यो विद्यभ्यश्चवो नमो नमः। आशीनेभ्यश्चयानेभ्यश्चवो नमो नमः। तवाभ्यो जाग्रद्भ्यश्चवो नमो नमः। तिष्ठभ्यो दावद्भ्यश्चवो नमो नमः। स्तवाभ्यश्चवावधिभ्यश्चवो नमो नमः। अश्वेभ्यो अश्वपतिभ्यश्चवो नमः नमः। व्याजिनीभ्यो विगत्यन्तेभ्यश्चवो नमो नमः। मुखनाभ्यः मृगंहदेभ्यश्चवो नमो नमः। कृतेभ्यो कृतपतिभ्यश्चवो नमो नमः। राधेभ्यो व्रातपतिभ्यश्चवो नमो नमः। गणेभ्यो गणपतिभ्यश्चवो नमो नमः। विरूपेभ्यः विश्वरूपेभ्यश्चवो नमो नमः। महद्भ्यः शुल्लकेभ्यश्चवो नमो नमः। रथेभ्यो रथेभ्यश्चवो नमो नमः। रथेभ्यो रथपतिभ्यश्चवो नमो नमः। सेनाभ्यः सेनानिभ्यश्चवो नमो नमः। क्षत्रभ्यः सङ्घहेतृभ्यश्चवो नमो नमः। तक्षभ्यो रथकारेभ्यश्चवो नमो नमः। कुलालेभ्यः कर्मारेभ्यश्चवो नमो नमः। कुञ्जिष्ठेभ्यो निषादेभ्यश्चवो नमो नमः। शिखरभ्यो तन्वकृभ्यश्चवो नमो नमः। मृगयभ्यस्त्वनेभ्यश्चवो नमो नमः। तवदेभ्यश्चवो नमः। नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय दिगन्ताय च याम्याय च क्षेम्याय च नमो गुरुवर्याय च कल्याय च नमस्कोऽज्याय च शाम्याय च नमो वन्याय च कक्षाय च नमस्वराय च प्रतिस्रवाय च नमः। आशुसेनाय च आसुरनाय च नमस्सूराय च वृन्देते च नमो वर्धिने च वर्धिने च नमो भूषणे च भूषणे च नमो प्रदाय च प्रसेनाय च नमो भव्याय च नमो कृष्णवे च प्रभुराय च
नमो भूताय च प्रतिवाय नमो दितिपते नमः दीक्षणे च दायिने च नमः स्वादिकाय च धन्वने च नमः सत्याय च भक्त्याय नमो कुलमानाय च विष्णवे च नमो नमोदितेभ्यो देवानागुण्यतेभ्यो नमो विष्णुभक्तेभ्यो नमः निरतेभ्यो नमः मे भक्तेभ्यः नमो वृक्षेभ्यो नमः हरिकेशेभ्यो नमः नमो विष्णुभक्तेभ्यो नमः नमः निरतेभ्यो नमः नमः मे भक्तेभ्यो नमः श्रेष्ठां सुपरिमां समागतस्य श्रीनन्दिकेश्वरस्वामिने नमः नानाविधवर्णप्रस्तावं ॐ अघोरेभ्यो घोरेभ्यो घोरघोरधरेभ्यो सर्वेभ्यो सर्वेभ्यो नमस्ते ऋतुभ्यः पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् योर्मुक्षेतमानुदात् ॐ श्री सप्तयार्घ्यदशूरहानिराजनं संवर्धनां निराजनं मत्सपन्नीं समस्तदां रक्षरक्षाचारजाले